जातस्य ध्रुवकुल एव तुङ्गकीर्तेरङ्गस्य व्यजनिसुदस्सवेन नामा यद्दोष व्यदिदमदिः स राजवर्यस्तोत्पादे निहितमना वनं गदोऽभूत्। जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुतः सः वेन नामा यद् दोष व्यदिदमदिः सः राजवर्यः त्वत्पादे निहितमनः वनं गदः अभूत्। पावोऽभीक्षितितलपालनाय वेना पौराद्यैरुपनिहितकठोरवीर्या सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौसीद्। पावः अपि क्षितितलपालनाय वेनः पौराद्यैः उपनिहितः कठोरवीर्यः सर्वेभ्यः निजबलम् एव सम्प्रशंसन् भूचक्रे तव यजनानि अयं न्यरौसीद्। सम्प्राप्ते हितकथनाय तापसौगे मत्तोऽन्यो भुवनपदेर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेन। सम्प्राप्ते हितकथनाय तापसौगे मत्तः अन्यः भुवनपतिः न कश्चन इति तद् निन्दावचनपरः मुनीश्वरैः तैः शापाग्नौ शलभदशाम् अनायि वेनः। तन्नाशाद् गलजनबीरुकैर्मुनीन्द्रैस्तन्मात्रा चिरपरिरक्षिते तदङ्गे त्यक्तागे परिमदिदादोरुदण्डाद् दोर्दण्डे परिमदिते त्वमाविरासि। तन्नाशाद् गलजनबीरुकैः मुनीन्द्रैः तन्मात्रा चिरपरिरक्षिते तद् अङ्के त्यक्त अगे त्यक्तागे परिमदिताद् अध ऊरुदण्डाद् दोर्दण्डे परिमदिते त्वम् आविरासि। विख्यात पृथुरिति तापसोपदिष्टै सूदाद्यै परिणुत भावि भूरिवीर्या वेनार्त्या कबलित सम्पदं दरिद्रीमाक्रान्तां निजधनुषा समामकार्षि। विख्यातः पृथुः इति तापसोपदिष्टैः सूदाद्यैः परिणुत भावि भूरिवीर्यः वेनार्त्या कबलित सम्पदं दरिद्रीम् आक्रान्तं निजधनुषा समाम् अकार्षि। भूयस्तां निजकुलमुख्यवल्सयुक्तैर्देवाद्यै समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि तानि तानि स्वच्छन्दं सुरभितनूमधूदुहस्तुम्। भूयः तां निजकुलमुख्यवल्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीनि अभिलषितानि तानि तानि स्वच्छन्दं सुरभितनुम् अदूदुह त्वम्।
आत्मानं यजति मगैस्त्वयि त्रिधामन्नारब्धे शततमवाजिमेदयाघे स्पर्धालु शतमग एत्यनीजवेषो हृत्वाश्वं तव तनयाद् पराजितोऽभूत्। आत्मानं यजति मगैः त्वयि त्रिधामन् आरब्धे शततमवाजिमेदयागे स्पर्धालुः शतमगः एत्यनीजवेषः हृत्वा अश्वं तव तनयाद् पराजितः अभूत्। देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्दाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिभुमैक्षदा स्वयं स्वम्। देवेन्द्रं मुहुः इति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्दाने कमलभवे क्रतोः समाप्तौ साक्षात् त्वं मधुरिभुम् ऐक्षदा स्वयं स्वम्। तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गां देविहितपदः कदापि देवा सत्रस्तं मुनिनिवहं हितानि शंसन्नैच्छिष्ट सनकमुखान् मुनीन् पुरस्तात्। तद् दत्तं वरम् उपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐच्छिष्टाः सनकमुखान् मुनीन् पुरस्तात्। विज्ञानं सनकमुखोदितं ददाना स्वात्मानं स्वयमगमो वनान्दसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौगं प्रशमय वादगेहवासिन्। विज्ञानं सनकमुखोदितं ददानः स्वात्मानं स्वयम् अगमः वनान्दसेवी तत्तादृक्पृथुवपुरीश सत्वरं मे रोगौगं प्रशमय वादगेहवासिन्।